सर्वत्र गोविंद नाम संकीर्तनम गोविंदा गोविंदा। प्रथम स्कंध अत नवमोध्याय सुत उवाच इति भीत प्रजाद्रोहात् सर्वधर्म विवत्सया ततो विनशनम प्रागाद यत्र देवव्रतो अपतत तदा ते भ्रातर सर्वे सदश्वैः स्वर्णभूषितैः अन्वगच्छन् रतैर्विप्रा व्यासदंयादयस्तथा भगवानपि विप्रर्षे रतेन सदनञ्जयः सतैर्व्यरोचत नृपः कुबेर इव गुह्यकैः दृष्ट्वा निपतितं भूमौ दिवस्युतमिवामरं प्रणीमुः पांडवा भीष्मं सानुघाः सह चक्रिणा तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तम राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवं पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदश्वो भरद्वाजः सशिष्यो रेणुकासुतः वसिष्ठ इन्द्र प्रमदः त्रितो घृत्समदोसितः कक्षीवान् गौतमो अत्रिश्च कौशिकोत सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्यैर्वुपेता जग्मुः कश्यपाङ्गिरसादयः तान् समेतान् महाभागान् उपलभ्य वसुतमः पूजयामास धर्मज्ञो देशकाल विभागवित् कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदिस्थं पूजयामास माययोपात विग्रहं पाण्डुपुत्रान् उपासीनान् प्रश्रय प्रेम संगतान् अभ्याचष्टानुराघाश्रैः अन्धीभूतेन चक्षुषा अहो कष्टम् अहो अन्यायम् यद्यूयम् धर्मनन्दनाः जीवितुम् नार्हत क्लिष्टम् विप्रधर्माच्युताश्रयाः संस्थिते अतिरते पाण्डौ पृता बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्तातो कवति मुहुः सर्वं कालकृतं मन्ये भवतां च यदप्रियं सफालो यद्वशे लोको वायोरिव घनावलिः यत्र धर्मसुतो राजा गदापाणिर्वृकोदरः कृष्णो स्त्रीकाण्डिवं चापम् सुहृत्कृष्णस्ततो विपत् न ह्यस्य कर्हि चिद्राजन् पुमान् वेदविदित्सितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोपिः तस्मादिदं दैवतन्त्रं व्यवस्य भरतर्षभ तस्यानुविहितो नाता नातपाहि प्रजाः प्रभो एष वै भगवान् साक्षाद् आद्यो नारायणः पुमान् मोहयन्मायया लोकं गूढश्चरति वृष्णिषु अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षिर्नारदः साक्षाद् भगवान् कपिलो नृप यन्मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरो सचिवं धूतं सौहृदा तत सारथिम् सर्वात्मनः समदृशो यद्वयस्यानहङ्कृतेः तत्कृतं मतिवैषम्यं निरवध्यस्य न क्वचित् तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितं यन्मे आसून् त्यजतः साक्षात् कृष्णो दर्शनमागतः भक्त्या वेश्य मनो यस्मिन् वाचा यन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः स देवदेवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हि नोम्यहं प्रसन्नः सारुणलोचनोल्लसत् मुखाम्बुजो ध्यानपतश्चतुर्भुजः सुत उवाच युधिष्ठिरस्तधा कर्ण्य शयानं शरपञ्जरे अपृच्छद्विविधान् धर्मान् ऋषीणां चानुशृण्वताम्
पुरुषस्वभावविहितान् यथावर्णं यथाश्रमं वैराग्यरागोपाधिभ्याम् आम्नातो भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकाममोक्षांश्च सगोपायान्यता मुनि नानाख्यान् इतिहासेषु वर्णयामास तत्त्ववित् धर्मं प्रवदतस्तस्य स कालः प्रत्युपस्थितः यो योगिनश्चन्दमृद्योः वाञ्छितस्तूत्तरायणः तदोपसंहृत्य गिरसहस्रणीः विमुक्तसङ्गं मनादिपूरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरस्थिते मीलितदृव्यधारयत् विशुद्धया धारणया हताशुभः तदीक्षयैवाशुगतायुधव्यतः निवृत्तसर्वेन्द्रियवृत्तिविभ्रमः तुष्टावजन्यं विसृजन् जनार्दनम् श्रीभीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूम्नि स्वसुखमुपगते क्वचिद्विहर्तुं प्रकृतिमुपेयुषि यद्भवप्रवाहः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्भरं दधाने वपुरलककुलावृताननाब्जं विजयसकेरतिरस्तु मेन वध्या युदितुरगरजो विधूम्रविश्वकचलुलित श्रमवार्यलङ्कृतासि मम निशितशरैर्विभिद्यमान त्वचि विलसत्कवचेस्तु कृष्णात्मा सपदि सकिवचो निशम्य मध्ये निजपरयोर्बलयोरतं निवेश्य स्थितवति परसैनिकायुरक्ष्णा हृतवति पार्थसखेरतिर्ममास्तु व्यवहितपृतनामुखं निरीक्ष्य स्वजनवदाद्विमुखस्य दोषबुद्ध्या कुमतिमहरधात्मविद्यया यः चरणरतिः परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञां हृतमधिकर्तुम् अवप्लुतो रतस्थः धृतरथचरणोऽव्ययाचलद्गुः हरिरिवहन्तुमिबं गतोत्तरीयः शितविशिकहतो विशीर्णधंशः क्षतजपरिप्लुता ततायिनो मे प्रसभमभिससारमद्वदार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्ब आततोत्रे धृतहयरश्मिनीतश्रिये क्षणीये भगवति रतिरस्तु मे मुमूर्षोः यमिह निरीक्ष्य हता गताः स्वरूपं ललितगतिविलासवल्गुहास प्रणयनिरीक्षण कल्पितोर्माणाः कृतमनुकृतवत्य उन्मदान्दाः प्रकृतिमगन् किल यस्य गोपवद्वः मुनिगणनृपवर्यसङ्कुलेन्तः सदसि युधिष्ठिरराजसूय येषां हर्हणम् उपपेद ईक्षणीयो मम दृशि गोचर एषा विरात्मा क्षितिपरमवरोपितुं कुरूणां श्वसन इवासृजतक्षवंशवह्निं तमिममहमनुवृतार्तिहाङ्ग्रीं हृदि परिरभ्य जगामि मर्त्यनीडं तमिममहमजं शरीरभाजां हृदि हृदि तिष्ठितम् आत्मकल्पितानां प्रतिदृशम् इव नैकधर्कम् एकं समधिगतोऽस्मि विदूतभेदमोहः सूत उवाच कृष्ण एवं भगवती मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानम् आवेश्य
स्वअन्तश्वास उपारमत् सम्पद्यमानामाज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीं वयांसीवधिनाज्ञये तत्र दुन्दुभयो नेदुः देवमानववादिताः शशंसुः साधवो राज्ञां कात्पीतोर्पुष्पवृष्टयः तस्य निर्हरणाधीने सम्परे तस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत् तुष्टुवुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभिः ततस्ते कृष्णहृदयाः स्वाश्रमान् प्रययुः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयं पितरं सान्त्वयामास गांधारीं च तपस्विनीं पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेन पितृपैतामहं विभुः। इति श्रीमद्भागवते महापुराणे पारमहंसं संहितायां प्रथमस्कन्धे युधिष्ठिरराज्यप्रलम्भो नाम नवमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।